हितोपदेशस्य अस्मिन् तृतीये व्याख्याने अहं भवतां सर्वेषां श्रोतॄणां स्वागतं करोमि। अस्य व्याख्यानस्य शीर्षकं वर्तते मित्रलाभे प्रमुखसुभाषितश्लोकाः। अहं द्वितीयव्याख्यानस्य अन्तिमे भागे उक्तवान् अस्मि यत् हितोपदेशे केवलं कथाः एव न सन्ति, अपितु अतीव मसृणाः सुभाषिताः श्लोकाः अपि सन्ति, येषां प्रभावः वस्तुतः अस्माकं जीवने भवितुमर्हति। अतः तादृशानां केषाञ्चित् प्रमुखाणां श्लोकानां व्याख्यानम् अतीव संक्षेपेण अहम् अत्र करिष्यामि। पूर्वं भवन्तः मित्रलाभस्य प्रस्तावं पठितवन्तः। तत्र कथं नारायणपण्डितः राजपुत्रान् शिक्षयितुं पशुपक्षी प्रभृतीनां कथां योजितवान्, तन्माध्यमेन तेषां कृते नीतिशिक्षां दत्तवान् इति भवन्तः सर्वे द्वितीयव्याख्याने श्रुतवन्तः सन्ति। तथैव प्रथमकथायां चित्रग्रीवस्य कपोतराजस्य कथां श्रुतवन्तः। तत्रैव काचिदेका अन्तर्वर्तिनी कथा आसीत् वृद्धव्याघ्रस्य अथ च पथिकस्य। सापि कथा भवता श्रुता एव। भवता एतद् ज्ञातमस्ति यत् वस्तुतः अविचार्य अस्माभिः किमपि न करणीयम्। एतदेव इयं कथा शिक्षयति। पथिकस्य कथा भवतु अथवा चित्रग्रीवस्य कथा भवतु, तत्र वस्तुतः विचारं कृत्वैव अस्माभिः स्वजीवनस्य निर्णयः स्वीकरणीयः। यत्किमपि करणीयं तद्विचार्य करणीयम् इत्येव तत्र प्रतिपाद्यविषयत्वेन चर्चितम् आसीत्। वस्तुतः सः चित्रग्रीवः तदानीं विचारितवान् आसीत् यद् अस्मिन् अरण्ये तण्डुलकणाः कथम् आगन्तुं शक्नुवन्ति, तथापि अन्यः तस्य यः सहयात्री आसीत् अथवा यः परिवारसदस्यः आसीत्, सः तेन वस्तुतः सम्मतः न आसीत्। सः विरोधं कृतवान् यद्वस्तुतः एवम् अस्माभिः भोजनादिविषये न विचारणीयं। तेन किम् अभवत्, सर्वे ये कपोताः सन् ते कपोताः जाले पतिताः। व्याधेन प्रसारिते जाले सर्वे पतिताः। अनन्तरं विपदिधैर्यम् इति विचार्य ते स्वमित्रस्य मूषकराजस्य हिरण्यकसविधे गतवन्तः। सः हिरण्यकः तान् स्वागतीकृत्य तेषां पाशमोचनं कृतवान्। अनन्तरं ते सर्वे पुनः गृहमागताः इति भवद्भिः सा कथा श्रुता। इदानीं वस्तुतः अन्याः अपि कथाः सन्ति, किन्तु यथा मया पूर्वमेव उक्तं यत् समयाभावात् अस्माभिः सर्वासां कथानाम् अत्र विवेचनं न क्रियते। कश्चन नियमः अस्ति, तन्नियमानुसारेण इदानीं तत्र सुभाषितानां केषाञ्चित् प्रमुखाणाम् अत्र अहं विवेचनं करोमि। तत्र सुभाषितानां महत्त्वम् एवमस्ति यत् एतेन किं भवति, कवेः या रचना भवति सा रचना वस्तुतः चमत्कारयुता भवति सुभाषितानां प्रयोगेण। अथ च सुभाषितश्लोकाः साक्षात् स्वप्रभावं श्रोतुः हृदये दर्शयन्ति। तत्श्रुत्वा अस्माकं मनः अतीव प्रसन्नं सः भवति। अत एव सुभाषितानां किमपि अन्यतरमेव महत्त्वं वर्तते साहित्यजगति, अस्माकं जीवने च। अत एव एतेषां सुभाषितश्लोकानां केषाञ्चन अहम् अत्र वर्णनं करोमि। तत्र सः आदौ वदति शोकस्थानसहस्राणि भयस्थानशतानि च दिवसे दिवसे मूढम् आविशन्ति न पंडितं। शोकस्थानसहस्राणि भयस्थानशतानि च एते किं कुर्वन्ति, दिवसे दिवसे मूढम् आविशन्ति। वस्तुतः पंडितं न आविशन्ति। यः पंडितः भवति, यः बुद्धिमान् भवति, तेषु एतेषां प्रभावः न भवति। एवमेव अग्रे वदति उत्थायोत्थाय बोद्धव्यं महद्भयमुपस्थितं मरणव्याधिशोकानां किमद्य निपतिष्यति इत्यपि। उत्थायोत्थाय बोद्धव्यं महद्भयमुपस्थितं मरणव्याधिशोकानां किमद्य निपतिष्यति। पुनः अग्रे अतीव महत्वपूर्णं पद्यमस्ति अनिष्टादिष्टलाभेपि न गतिर्जायते शुभा यत्रास्ते विषसंसर्गः अमृतं तदपि मृत्यवे। सः भवति यदि अनिष्टात्
कस्माच्चित् अनिष्टाद् वस्तुनः यदि अस्माकम् इष्टलाभः भवति, कश्चन दुष्टः अस्माकं कृते आनीय यदि किमपि ददाति तर्हि शुभागतिर्न जायते। वस्तुतः अनिष्टः यः भवति सः अस्माकं कल्याणं कदापि कल्पयितुं न शक्नोति। तदानीम् अस्माभिः विचारणीयं यत् एतत् अनिष्टादिष्टलाभः कथं भवति। यदि न विचारयति तो सः कविः वदति विषसंसर्गः यत्र आस्ते यस्मिन् अमृते विषस्य संसर्गः वर्तते तद् अमृतं वस्तुतः मृत्यवे एव भवति, तद् अमृतमपि मृत्युकारकमेव भवति, तस्तेन अस्माकं शुभागतिः न जायते इत्येव अभिप्रायः। सः शिक्षयति अस्मान् यत् अनिष्टाद् इष्टलाभः कदापि न स्वीकरणीयः, यतो हि अमृतसदृशोऽपि पदार्थः विषस्य संसर्गात् मृत्युकारकं भवति। एवं न संशयम् अनारुह्य नरो भद्राणि पश्यति, संशयं पुनरारुह्य यदि जीवति पश्यति। एतदपि बहु समीचीनं पद्यं वर्तते। पुनः अग्रे इतोपि अधिकं मनोहरं पद्यं वर्तते। मनस्यन्यत् वचस्यन्यत् कार्यमन्यत् दुरात्मनां, मनस्येकं वचस्येकं कर्मण्येकं महात्मनाम्। अत्र दुरात्म शब्देन दुष्टाः ये जनाः सन्ति तेषां लक्षणं वदति कि ये दुष्टाः जनाः भवन्ति तेषां मनसि अन्यत् भवति, ते मनसि अन्यत्, तेषाम् अस्माकं विषये मनसि अन्यदस्ति, किन्तु वचसा ते किमपि अन्यत् वदन्ति। ते वदन्ति भवान् अतीव मम प्रियः वर्तते, किन्तु वस्तुतः प्रियः वयं न भवामः तेषां कृते, किन्तु धूर्ताः किं कुर्वन्ति, मनसि अन्यत्र रक्षयन्ति, वचसि अन्यत्र रक्षयन्ति, अथ च कार्यम् अन्यत् कुर्वन्ति। किन्तु ये महात्मानः भवन्ति, उदारचरिताः ये भवन्ति, तेषां यद् मनसि भवति तदेव वचसि भवति, तदेव कर्मण्यपि भवति। अतः महात्मवद् अस्माभिः आचरणीयं, दुरात्मवद् अस्माभिः न आचरणीयम् इत्येव सः वदति। पुनः अग्रे वदति आयुः वित्तं गृहच्छिद्रं मन्त्रमैथुनभेषजं तपोदानापमानं च नवगोप्यानि यत्नतः। एतानि यानि नव सन्ति तानि नव यत्नतः गोप्यानि, अर्थात कस्मैचिदपि एतेषां विषये न वक्तव्यं। किमस्ति? एकम् आयुः। स्वीयम् आयुः कुत्रापि केनचिदपि कुत्रापि न वक्तव्यं। पुनः यद् वित्तम् अस्ति, बहुत सविधे यद् धनम् अस्ति तदपि बहुत्र न वक्तव्यं, दुष्टानां सविधे तु कदापि न वक्तव्यं। पुनः गृहच्छिद्रं, गृहच्छिद्र शब्देन गृहे या कदाचित् न्यूनता अस्ति भवतः, तो गृहच्छिद्रम् एतदपि कुत्रचित् न वक्तव्यं। पुनः यद् मन्त्रः यः भवति, मंत्रोपि गुरुणा शिक्षितः, मित्रेण शिक्षितः अथवा कुलपरम्परातः शिक्षितः यः मन्त्रः अस्ति स मन्त्रोपि अस्माभिः कुत्रापि न वक्तव्यः। एवमेव मैथुनविषयेपि कुत्रापि न वक्तव्यम्। अथ च अस्माकं यद् भेषजं भवति, भेषजम् अर्थात् औषधं भवति, औषधविषयेपि कुत्रापि न वक्तव्यम्। एवमेव स्वतपश्चर्या विषयेपि न वक्तव्यम्। तपः यद् भवति, अस्माभिः यत् तपः आचर्यते तदपि न वक्तव्यम्। अस्माभिः यद् दानं दीयते तदपि न वक्तव्यम्। पुनः यद् अपमानम् अस्माभिः भवति, अस्माकं भवति, कोऽपि यदि अपमानयति अस्मान् तर्हि तदपि कुत्रापि न वक्तव्यम्। एतानि नव यत्नतः गोप्यानि, न केवलं गोप्यानि वदति, सः वदति एतानि नव यत्नतः गोप्यानि सन्ति। अतएव अस्माभिः एतेषां पुनः एकवारं शृण्वन्तु। आयुः वित्तं गृहच्छिद्रं मन्त्रमैथुनभेषजं तपोदानापमानं च नवगोप्यानि यत्नतः। एतेषां विषये कुत्रापि चर्चा अन्यैः साकं न करणीया। पुनः इज्याध्ययन दानानि तपः सत्यं धृतिः क्षमा अलोभ इति मार्गोऽयं धर्मस्याष्टविधः स्मृतः। अष्टविधः धर्मस्य मार्गः वर्तते। अष्टविधः धर्मस्य मार्गः कः वर्तते? इज्या, इज्या माने यज्ञाचरणम्, अध्ययनं वर्तते, पुनः दानानि। तो इज्या च अध्ययनं च दानं च इति इज्याध्ययन दानानि। तो ये एतानि त्रीणि, इज्या यज्ञकरणम्, अध्ययनम्, पुनः दानम्। तपः सत्यं धृतिः धैर्यं
क्षमा, अलोभः, लोभः कुत्रापि अस्माकं न भवेत् इति एते ये अष्टौ सन्ति ते धर्मस्य मार्गरूपेण परिगण्यन्ते। अतः एतेषाम् आचरणम् अस्माभिः सर्वदा करणीयम्, एतैः अस्माकं कल्याणं भवति। पुनः तत्र पूर्वश्चतुर्वर्गो दम्भार्थमपि सेव्यते, उत्तरस्तु चतुर्वर्गो महात्मान्येव तिष्ठति इत्यपि सः उक्तवान् अस्ति। पुनः अग्रे यद्वदति तत् एतदपि अतीव उपयोगी वर्तते। मातृवत् परदारेषु परद्रव्येषु लोष्ठवत् आत्मोत्सर्वभूतेषु यः पश्यति स पंडितः। परदारेषु मातृवत्, यथा अस्माकं माता पूज्या भवति तद्वत् परदाराः अस्माकं पूज्याः। एवं कृत्वा मातृवत् परदारेषु व्यवहर्तव्यं। परस्त्रीषु अस्माभिः किं कर्तव्यं? मातृवत् व्यवहर्तव्यं। सा अस्माकं माता इति परिगणनीयम्। एवं यह परद्रव्यं यदस्ति, परेषां यद् धनं वर्तते तत्र अस्माकं लोष्ठवद् व्यवहारः भवेत्। एतद् अस्माकं कृते लोष्ठमस्ति, तेन अस्माकं किमपि प्रयोजनं नास्ति, एतद् अस्माकं कृते निर्मूल्यमस्ति इति व्यवहारः भवेत्। पुनः सर्वभूतेषु आत्मवत्, सर्वे ये प्राणिनः सन्ति संसारे तेषु आत्मवत् अस्माकं व्यवहारः स्यात्। यस्य करणेन अस्माकं सुखं भवति तदा अन्यैः भूतैः सह अस्माभिः व्यवहरणीयं। यैः आचरणैः अस्माकं पीडा भवति तत् अस्माभिः अन्यभूतेषु न व्यवहरणीयं। तो एवं यः सर्वभूतेषु पश्यति सः वस्तुतः पंडितः अस्ति, तस्य अन्यस्य कस्यचित् ज्ञानस्य आवश्यकता न भवति। पुनः अग्रे वदति सर्वस्य हि परीक्षन्ते स्वभावानेतरे गुणाः, अतीत्य हि गुणान् सर्वान् स्वभावो मूर्ध्नि वर्तते। वदति सर्वस्य स्वभावाः एव परीक्षन्ते, इतरे गुणाः न। वस्तुतः अस्माकं यः स्वभावः वर्तते स स्वभावः एव परीक्षणस्य विषयः भवति। अस्माकं स्वभावः कीदृशः अस्ति? यदि अन्ये गुणाः अस्माकं सन्ति तेषां गुणानाम् अन्यैः तु प्रयोजनमेव नास्ति, अतः तेषां परीक्षणं कोऽपि न करोति। यदि वस्तुतः किमस्ति, अन्ये सर्वेपि गुणाः महत्त्वपूर्णाः सन्ति, किन्तु स्वभावः अस्माकं वर्तते सः सर्वतः मूर्ध्नि वर्तते। मूर्ध्नि वर्तते अर्थात् सर्वतः श्रेष्ठः वर्तते। अतः स्वभावः अस्माकं सम्यक् स्यात्। अस्माकं स्वभावः सम्यक् स्यात्, अस्माभिः अतीव सरलस्वभावेन व्यवहारः करणीयः। पुनः अग्रे वदति स हि गगनविहारी कल्मषध्वंसकारी दशशतकरधारी ज्योतिषां मध्यचारी विधिरपि विधियोगात् ग्रस्यते राहुणासौ लिखितमपि ललाटे प्रोज्झितुं कः समर्थः। लिखितमपि ललाटे प्रोज्झितुं कः समर्थः इति मुख्यं वक्तव्यमस्ति कवेः। सः वदति कि गगनविहारी यः वर्तते, पुनः यः कल्मषध्वंसकारी अंधकारस्य नाशकः वर्तते। गगनविहारी अर्थात गगने विहारं करोति, सर्वथा उपरि वर्तते। कल्मषध्वंसकारी अर्थात अस्माकं अंधकारस्य अज्ञानस्य नाशकः वर्तते। अथ दशशतकरधारी, सहस्रकिरणाः सन्ति। कर शब्दः अत्र किरणवाचकः वर्तते, तो दशशतकरधारी यः वर्तते। अज्योतिषां मध्यचारी, अंधकारः कुत्रापि नास्ति यस्य, ज्योतिष्मतां मध्ये यः चरति विहरति, तादृशः यः विधुः अस्ति, चंद्रः अस्ति, सोऽपि विधियोगात् भाग्यात् किं करोति? राहुणा गृह्यते। राहु तमपि ग्रसति। अतः किं भवति? वस्तुतः यत् अस्माकं ललाटे लिखितं वर्तते, अस्माकं भाग्ये लिखितं वर्तते, तं त्यक्तुं कोऽपि समर्थः न भवति। यदि नाम चन्द्रस्य तादृशं कष्टं, यदि नाम सूर्यस्य तादृशं कष्टं भवति, तर्हि अस्माकं का कथा। अतः यदा कदाचित् विपत्तिः आयाति तदा अस्माभिः धैर्येण भाव्यं, धैर्येण तस्य विपत्तेः निदानं चिन्तनीयम् इत्येव अस्य अभिप्रायः। पुनः अग्रे वदति सुजीर्णमन्नं सुविचक्षणः सुतः सुशासिता स्त्री नृपतिः सुसेवितः सुचिन्त्य चोक्तं सुविचार्य यत्कृतं सुदीर्घकालेऽपि न याति विक्रियाम्। सः वदति सुजीर्णम् अन्नं यस्य पाकः सम्यक्तया जातः वर्तते तादृशं
अन्नम अथ च सुविचक्षणः सुतः, यह सुतः माने पुत्रः अस्ति, सः यदि सुविचक्षणः अस्ति, सम्यक्तया शास्त्रादीनाम् अध्ययनं कृतवान् अस्ति, लोकव्यवहारे निपुणः अस्ति, ज्येष्ठानां सम्माननं करोति, कनिष्ठेषु तस्य प्रीतिः वर्तते, तादृशः यदि सुतः अस्ति, अथ च यदि स्त्री सुशासिता अस्ति, सुशासने पत्युः आदेशपालने गृहसदस्यानाम् अन्येषां यथा योग्यम आदेशम सा स्वीकरोति तर्हि और अन्यत नृपति सुसेवितः, नृपति यदि सुसेवितः अस्ति तस्य सेवा सम्यक्तया कृता, तस्य आज्ञायाः अनुसरणम् अस्माभिः कृतं तर्हि अन्यत् किं सुचिन्त्य उक्तम्, सुचिन्त्य माने सुविचार्य उक्तम, चिंतनं कृत्वा यदुक्तं भवति, और सुविचार्य यत् कार्यम् अस्माभिः सुविचार्य क्रियते, एतानि सुदीर्घकालेपि न याति विक्रियां, तो एते सुदीर्घकालेपि कदापि विक्रियां न यान्ति, अर्थात एतेषु कुत्रापि विक्रिया विकारः न उत्पद्यते। सुजीर्णम् अन्नं विकारं न जनयति, सुविचक्षणः सुतः कदापि विकारं न जनयति, सुशासिता स्त्री कदापि विकारं न जनयति, नृपतिः सुसेवितः कदापि विक्रियां न जनयति, एवमेव सुचिन्त्य यद् भवद्भिः उक्तमस्ति तदपि विकारं न जनयति, एवमेव यत् सुविचार्य यत् कार्यं भवद्भिः कृतं वर्तते तत् कदापि विक्रियां न जनयति। एतदपि अस्माकं जीवनस्य कृते अतीव उपयोगी पद्यं वर्तते। एकम् अन्यदपि पद्यं वर्तते, असंभवं हेम मृगस्य जन्म तथापि रामो लुलुभे मृगाय, प्रायः समापन्न विपत्ति काले धियोपि पुंसां मलिनी भवन्ति अथवा मलिना भवन्ति। हेम मृगस्य जन्म असंभवं, स्वर्ण मृगः जनिं प्राप्नोति इति तु असंभवमेव, ततोपि असंभवं वर्तते रामस्य तत्र लोभः, मृगस्य मृगाय यः लोभः रामस्य मनसि आगतः सोपि सः ततोपि असंभवं वर्तते। किन्तु किं वर्तते, प्रायः समापन्न विपत्ति काले, यदा विपत्ति कालः समापन्नः भवति तदानीं किं भवति, पुंसाम अर्थात महापुरुषाणामपि बुद्धि मलिना भवन्ति, धिया बुद्धयः मलिनाः भवन्ति, अर्थात तेषामपि विचारशक्तिः क्षीणा भवति। अत एव रामः स्वर्णमृगस्य, रामः जानाति स्म यत् स्वर्णमृगस्य जन्म कदापि न भवितुमर्हति, भवति चेदपि एकवारं भवतु नाम, तथापि रामस्य तत्र मृगस्य स्वर्णमृगस्य कृते लोभः इति अतीव आश्चर्यकरं। तथापि यदा विपत्तिः आयाति मनुष्याणां कृते मनुष्येषु, तदानीं तेषां विचारशक्तिः अतीव क्षीणा भवति इत्येव निर्धारयन्ति विद्वांसः। अग्रे वदति, ईर्षी घृणीत्वसन्तुष्टः क्रोधनो नित्यशङ्कितः परभोग्योपजीवी च षडेते दुःखभागिनः। एते षड् जनाः ये भवन्ति ते दुःखभागिनः भवन्ति, तेषां जीवने सर्वदा दुःखमेव भवति, अन्यत् किमपि न भवितुमर्हति। ईर्षी अर्थात ईर्ष्यावान्, घृणी अर्थात घृणावान्, असन्तुष्टः यस्य कदापि सन्तुष्टिः न भवति, क्रोधनः यः सर्वदा क्रोधी भवति, और नित्यशङ्कितः यः सर्वदा शङ्कालु भवति, और पुनः परभाग्योपजीवी, यह परेषां भाग्येषु जीवति अर्थात परभागान् उपभुज्य जीवति, एते कदापि सुखं न प्राप्नुवन्ति। अतः अस्माभिः ईर्ष्या न करणीया, अस्माभिः घृणा न करणीया, अस्माभिः सन्तुष्टैः भाव्यम्, अस्माभिः क्रोधस्य आचरणं न करणीयम्, अस्माभिः नित्यशङ्का न करणीया। शास्त्रादिषु तु शङ्का करणीया, किन्तु जीवनस्य अन्येषु पक्षेषु शङ्का न स्यात्। अग्रे वदति, अल्पानामपि वस्तूनां संहृतिः कार्यसाधिका तृणैर्गुणत्वमापन्नैर्बध्यते मत्तदन्तिनः। सः वदति, अल्पानां वस्तूनां संहतिः कार्यसाधिका भवति। यह अल्पाः माने अतीव निर्बलाः, निर्बलानि यानि वस्तूनि भवन्ति, तेषां यदि संहतिः भवति, ते एकत्रीभूय यदि कार्यं कुर्वन्ति तदा कार्यस्य सिद्धिः भवति। किं कथं, तृणैः यत् तृणं भवति तत् तृणं कदापि किमपि साधयितुं न शक्नोति,
किंतु यदा तद्गुणत्वम् आपद्यते माने रज्जुरूपेण तत् परिणमते तदा मत्तिदन्तिनः अपि मत्तेन बध्यन्ते। अतः अस्माभिः संघीभूय कार्यं करणीयं, परस्परं मैत्री भावेन अस्माभिः एकीभूय सर्वं कार्यं साधनीयम्। आपदर्थे धनं रक्षेत् दारान् रक्षेत् धनैरपि, आत्मानं सततं रक्षेत् दारैरपि धनैरपि। सः वदति धनं किमर्थं रक्षेत्? आपदर्थे, कदाचित् आपत्तिः आगन्तुं शक्नोति इति कृत्वा आपदर्थे धनं रक्षेत्। पुनः धनैः अपि दारान् रक्षेत् और आत्मानं सततं रक्षेत्। आत्मनः रक्षा सर्वदा करणीया, दारापेक्षया अपि आत्मनः रक्षा करणीया, धनापेक्षया अपि आत्मनः रक्षा करणीया। एवमेव जातिमात्रेण किं कश्चित् बध्यते पूज्यते क्वचित्, व्यवहारं परिज्ञाय बद्ध्या पूज्यो अथवा भवेत्। कहते हैं जाति मात्रेण, जन्म मात्रेण कोऽपि कुत्रचिदपि न तो बद्ध्या भवति न तो पूज्यः भवति। जन्म मात्रेण अयम् अत्र जन्म लब्धवान् अतः पूज्यः, अथवा अयम् अत्र जन्म लब्धवान् इति कृत्वा बद्धः इति वस्तुतः न भवति। व्यवहारं परिज्ञाय, तस्य व्यवहारः कीदृशः अस्ति इति परिज्ञाय अर्थात् ज्ञात्वा सः जनाः तं पूज्यम् अथवा बध्यं स्वीकुर्वन्ति। यस्य व्यवहारः सम्यक् अस्ति सः पूज्यः, यस्य व्यवहारः सम्यक् नास्ति सः बध्यः इति जनाः व्यवहारेण तस्य निर्धारयन्ति। पुनः तावद्भयस्य भेतव्यं यावद्भयमनागतम्, आगतं तु भयं वीक्ष्य नरः कुर्याद् यथोचितम्। अस्माकं भयस्य भीतिः भवति, भयस्य भीतिः अवश्यं भवेत्, किंतु भयस्य भीतिः तावत् भवेत् यावत् भयम् आगतं नास्ति, भवतः सम्मुखे नास्ति तावत् भयस्य भीतिः भवेत्। किंतु यदा भयं सम्मुखे समुपस्थितमस्ति तदानीम् अस्माभिः यथोचितं करणीयं। कथं तस्य परिहारः भवितुमर्हति, कथम् आत्मरक्षणं वयं कर्तुं शक्नुमः इति तत्र विचारणीयं। पुनः अरौप्युचितं कार्यम् आतिथ्यं गृहमागते छेत्तुः पार्श्वगतां छायां नोपसंहरते द्रुमः। कहते हैं यदि कश्चन शत्रुः अपि अस्माकं गृहम् आगतः अस्ति तर्हि तस्य आतिथ्यम् अस्माभिः करणीयं, गृहात् बहिः सः न करणीयः। यदि शत्रुः गृहं प्राप्तः अस्ति तर्हि तस्य अस्माभिः आतिथ्यं करणीयं। तस्य दृष्टान्तं यच्छन्ति यत् छेत्तुः, यह छेत्ता वर्तते, वृक्षाणां विनाशकः वर्तते, वृक्षाणां कर्तकः वर्तते, सोपि यदा छेत्ता आयाति, कर्तनार्थम आयाति अथवा वृक्षस्य कर्तकः आयाति तो सः वृक्षः स्वछायां नोपसंहरते, कदापि उपसंहरणं छायास्य न करोति, छायायाः न करोति, अपितु किं करोति, यथा अस्मादृशाः वृक्षप्रियाः गच्छन्ति तद्वत् तो अस्माकं कृते वृक्षः यथा छायां ददाति तद्वत् छेत्तुः कृतेपि छायां ददाति। पुनः सन्त एव सतां नित्यम् आपदुद्धरणक्षमाः, गजानां पङ्कमग्नानां गजा एव धुरन्धराः। वदति सन्तः एव सतां नित्यम् आपदुद्धरणक्षमाः। ये सन्तः भवन्ति, सज्जनाः भवन्ति, ते एव सज्जनानाम् अर्थात आपत्तेः उद्धरणक्षमाः भवन्ति, अर्थात उद्धारे निपुणाः भवन्ति। कथं? यदि गजः पङ्कमग्नः भवति तर्हि गजाः एव तस्य रक्षणे समर्थाः भवन्ति, न तु मानवाः। अतः सन्तः एव सतां नित्यम् आपदुद्धरणक्षमाः इति वदति। यदा सत्संगरहितो भविष्यसि तदा सज्जनगोष्ठीषु पतिष्यसि इत्यपि अतीव समीचीनं पद्यं वर्तते। पुनः तेनाधीतं श्रुतं तेन सर्वमनुष्ठितं, येनासाः पृष्ठतः कृत्वा नैरास्यम् अवलम्बितम् इत्यपि वर्तते। माने तेन अधीतं, तेनैव श्रुतं, तेनैव सर्वमनुष्ठितं, येन आसाः पृष्ठतः कृत्वा नैरास्यम् अवलम्बितं। वस्तुतः एतादृशः यः नास्ति, तेन कृतम् अध्ययनं, तेन कृतं श्रवणं, तेन कृतम् अनुष्ठानं सफलं न भवति। को धर्मो भूतदया किं सौख्यम अरोगिता जगति जन्तोः, कः स्नेहः सद्भावः किं पाण्डित्यं परिच्छेदः इति
इत्यपि एकमस्ति। दानं प्रियवाक्सहितं ज्ञानम् अगर्वे क्षमान्वितं शौर्यं वित्तं त्यागनियुक्तं दुर्लभम एतत् चतुष्टयं लोके। शास्त्राण्यधीत्यापि भवन्ति मूर्खा यस्तु क्रियावान् पुरुषः स विद्वान् सुचिन्तितं चौषधमातुराणां न नाम मात्रेण करोत्यरोगम। सः वदति कि केचन तादृशाः अपि भवन्ति ये शास्त्राणि अधीत्यापि मूर्खाः भवन्ति, किन्तु यः पुरुषः क्रियावान् भवति स एव विद्वान् भवति। सः वदति आतुराणां सुचिन्तितम् औषधम् एव तम अरोगम करोति नाम मात्रेण किमपि औषधम अरोगम करोति। यदा आतुराणां रोगिणाम् औषधं तेभ्यः दीयते तदैव तस्य सेवनेनैव रोगः दूरीभवति, न तु नाममात्रेण संकीर्तनात् रोगः दूरीभवति। पुनः स्थानमुत्सृज्य गच्छन्ति सिंहाः सत्पुरुषाः गजाः तत्रैव निधनं याति काकाः कापुरुषा मृगाः। वदति ये सिंहाः भवन्ति, सत्पुरुषाः भवन्ति, गजाः भवन्ति, ते स्थानमुत्सर्ज्य गच्छन्ति। ये काकाः भवन्ति, कापुरुषाः भवन्ति और मृगाः भवन्ति, ते तत्रैव निधनं यान्ति। यो ध्रुवाणि परित्यज्य अध्रुवाणि निषेवते ध्रुवाणि तस्य नश्यन्ति अध्रुवं नष्टमेव हि। यह जनः ध्रुवाणि माने निश्चितं यद्वर्तते तत्परित्यज्य अनिश्चितं प्रतिधावति तस्य ध्रुवमपि नष्टं भवति अध्रुवं तु नष्टं भवत्येव। एवं भवद्भिः अत्र अस्माभिः किं कृतम्? अत्र वस्तुतः अस्मिन् पाठे अस्माभिः सुभाषितानां केषाञ्चित् अतिप्रमुखाणाम् अध्ययनं कृतं। यादृशानि पद्यानि अस्माभिः अत्र उद्धृतानि तादृशानि इतोपि अधिकानि पदानि तत्र विलसन्ति। वस्तुतः तानि पद्यानि अतीव मनोहारिणी सन्ति। तेषां पद्यानाम् अस्माभिः पुनः पुनः अभ्यासः करणीयः, पुनः पुनः अध्ययनं करणीयं। तेन वस्तुतः अस्माकमपि विचारे किंचित् परिवर्तनं भवितुमर्हति, अस्माकं जीवनं सफलं भवितुमर्हति। वस्तुतः एतानि यानि पद्यानि सन्ति तानि अस्माकं पूर्वजानाम् अनुभवात् रचितानि सन्ति। अत एव अस्माभिः एतेषां सेवनम्, एतेषाम् अध्ययनम्, एतेषां शिक्षानुसारेण आचरणम् अवश्यं करणीयम्। अस्माभिः त्रिषु पाठेषु अध्ययनं कृतं हितोपदेशान्तर्वर्ती मित्रलाभस्य। मित्रलाभः भवतां पाठ्यक्रमे आसीत्। तत्र अस्माभिः मया किं चिन्तितं यत् नीतिकथानाम् उद्भवादिविषयेपि चर्चा करणीया, येन भवतां किञ्चित् परिज्ञानं भवितुमर्हति। अग्रे उच्चकक्षासु गत्वा भवन्तः एतादृशनीतिकथानां विषये ज्ञातुं शक्नुवन्ति। अत एव नीतिकथानाम् अतीव संक्षिप्तः उद्भवः विकासश्च मया चर्चितः। तत्रैव लोककथानां विषयेपि अहं किञ्चित् उक्तवान् अस्मि। पुनः कथासाहित्यस्य उद्गमविषयेपि अहं तत्र विचारितवान्। तदनन्तरं पंचतन्त्रस्य परिचयः प्रसङ्गात् अहं दत्तवान्। वस्तुतः हितोपदेशः यः वर्तते, यत्र भवतां मित्रलाभः यस्य अंशः मित्रलाभः वर्तते, सः हितोपदेशग्रन्थः पंचतन्त्रे एव आश्रितः वर्तते। अतः पंचतन्त्रस्य परिचयं किञ्चित् अहम् अत्र प्रस्तुतवान्। अनन्तरं हितोपदेशस्यापि किञ्चित् अतीव संक्षिप्तं परिचयं दत्त्वा पुनः तत्र किं किम् अस्ति, कथं कथं तस्य विभागः अस्ति, कः तस्य लेखकः अस्ति इति नारायणपण्डितस्य नामग्राहपूर्वकम् अहं तस्य परिचयं दत्तवान्। पुनः मित्रलाभस्य यः प्रस्तावः वर्तते तद्विषयेपि भवन्तः द्वितीयव्याख्याने श्रुतवन्तः। एवमेव कथायाः स्वरूपादिविषयेपि अहं किञ्चित् उक्तवान् अस्मि। तदनन्तरं प्रथमा या चित्रग्रीवस्य कथा वर्तते तद्विषयेपि अहं किञ्चित् उक्तवान्। तदनन्तरं हितोपदेशे अन्तिमे अस्मिन् व्याख्याने हितोपदेशे ये प्रमुखसुभाषितश्लोकाः आसन् तेषां विषयेपि अहं चर्चाम् अत्र कृतवान्। भवन्तः सर्वे अतीव मनोयोगेन एतत् सर्वं श्रुतवन्तः सन्ति। भवन्तः सर्वे अतीव समर्पणभावेन एतेषां श्लोकानाम् अध्ययनं करिष्यन्ति इति सर्वं विचार्य अहम् अतीव प्रसन्नताम् अनुभवामि। अथ च
एतत् सर्वं स्वजीवने भवन्तः एतां शिक्षां भवन्तः स्वजीवने अवश्यं धारयिष्यन्ति इत्यपि अहं विश्वसिमि। अत एव पुनः पुनः वर्धापनं दत्वा पुनः पुनः शुभकामनां च दत्वा अहं पुनः भवतां एतस्मात् व्याख्यानात् विरमामि। धन्यवादः। तावत् शुभमस्तु।